नियोज्य कल्पनीयोऽत्र विध्यर्थानुपपत्तितः न चोपनयनस्य अंगभावः अस्ति अध्यापनं प्रति द्वितीया श्रुति सामर्थ्यात् सा माणवक संस्क्रिया तथा सति अंतरंगत्वादंगम अध्ययनस्य तत् इति। अत्र प्राभाकरमतं खण्डयति अध्यापनं प्रति अध्ययनम् अंगम इति उपनयनम् अंगम इति भवता उच्यते तदयुक्तं कथम् इति चेत् भवतां पक्षे नियोज्यः कल्पनीयः। नियोज्यः नाम कः इति अत्र इदानीमेव वक्ष्यते। नियोज्य शब्दस्य एवम् अर्थः भवतु कर्ता इति भवतु अर्थः। अत्र कः अत्र नियोज्यः इति कल्पनीयं भवति कुतः विध्यर्थ अनुपपत्तितः विधिः नियोगः नियोगस्तावत् नियोज्यं विना न भवति किल। कश्चन नियोज्यः नास्ति चेत् नियोगः कथं भवति। न च उपनयनस्य अंगभावः अस्ति अध्यापनं प्रति उपनयनम् अध्यापनं प्रति अंगं नास्ति। श्लोकस्य यथा श्रुतार्थः मया उच्यते विवरणं स्वयमेव ग्रन्थकारः करोति। द्वितीया श्रुति सामर्थ्यात् सा माणवक संस्क्रिया। उपनयनं तावत् माणवकस्य संस्कारः। कुतः माणवकम् उपनयीत इति किल अस्ति। 8 वर्षं ब्राह्मणम् उपनयीत इति किल अस्ति। द्वितीया श्रुतिः वर्तते। तया श्रुत्या ब्राह्मणस्य नाम माणवकस्य अयं संस्कारः इति ज्ञायते। तथा सति अंतरंगत्वात् तर्हि अंतरंगत्वात् सामानाधिकरण्यात् माणवकस्य अध्ययनं प्रति उपनयनम् अंगम् इति श्लोकद्वयस्य अर्थः विवृणोति। पश्यतु यत्तावत् नियोज्याभावात् अप्रयोजकत्वम् अध्ययन विधेः इति तत् अयुक्तम्। नियोज्यः नास्ति चेत् अध्ययन विधिः अप्रयोजकः। तत् नियोज्यः कश्चन अपेक्षितः। नियोज्यः नास्ति चेत् अध्ययनं तावत् विधातुं न शक्यते। नाम यत्किमपि लौकिकभाषया वक्तव्यं चेत् यत्किमपि विधीयते चेत् तस्य कर्ता अपेक्षितः किल। कर्ता समुद्रं तरेत् इति विधिः भवति चेत् तस्य कर्ता कः अनुष्ठाता अपेक्षितः। तत्र नियोज्याभावात् अध्ययन विधेः अप्रयोजकत्वं नाम अध्ययन विधिः उपनयनं प्रति अध्ययन विधिः अध्ययनं प्रति प्रयोजकः नास्ति इति तत्र उक्तम्। नियोज्यः तत्र सिद्धान्तः कः अध्यापन विधि प्रयुक्तम् अध्ययनम् इति प्राभाकर सिद्धान्तः किल। तत्र प्राभाकरेण किम् उक्तमस्ति इति चेत् तत्र अध्यापन विधि प्रयुक्तम् अध्ययनम् इदञ्च अध्ययनम् अत्र स्वाध्यायोऽध्येतव्यः इत्यत्र विधातुं न शक्यते। नियोज्यः नास्ति केन स्वाध्यायः अध्येतव्यः उक्तं वा तत्र इति प्राभाकरेण उक्तं। स्वाध्यायोऽध्येतव्यः इत्यत्र कर्ता नोक्तः किल अधिकारी नोक्तः इति तत्र वदति अभावासिद्धेः नियोज्यः नास्ति इति कथम् उच्यते। अश्रुतस्यापि विश्वजिदादिवत् कल्पनात् विश्वजिता यजेत इति वाक्यम् अस्ति। तत्र नियोज्यः न श्रुतः कः विश्वजिता यजेत किमपि नोक्तम्। अस्माभिः कथं कल्प्यते स्वर्गकामः विश्वजिता यजेत इति कल्प्यते वा न वा। तद्वत् अत्रापि स्वाध्यायोऽध्येतव्यः इत्यत्र अश्रुतः अपि अधिकारी कल्प्यते इति। कार्यं हि विध्यर्थः संबंधि शब्दश्चायं कार्यमिति विध्यर्थः कार्यम् इदमेव प्राभाकरमतं स्वयमेव अनुवदति सम्यक्। विधेः अर्थः कः कार्यम् कार्यं विध्यर्थः। किं कार्यम् अपूर्वमेव कार्यं तेषां मते अपूर्वमेव कार्यं विध्यर्थः इति पक्षः उदयनाचार्यैः न्यायकुसुमाञ्जलौ
अनुद्य खण्डितः तर्कताण्डवे तत्र विधिवादे दशधा वा विकल्पं कृत्वा कार्यशब्दार्थः एवं भवितुमर्हति इति विकल्पं कृत्वा खण्डनं कृतमस्ति। एवञ्च कार्यं विध्यर्थः इति अस्ति किल, स पक्षः तत्र अस्माभिः सम्यक् अवगन्तुं शक्यते। तथापि सामान्यतः वक्तव्यं चेत् कार्यं नाम अपूर्वम् इति। कार्यं विध्यर्थः, कार्यम् इत्युक्ते नियोज्यो नाम कः इति आगच्छति। कार्यं नाम शब्दः सम्बन्धी शब्दः, कस्य इदं कार्यम् इति सम्बन्धि अपेक्षा वर्तते वर्तते कार्यं देवदत्तेन कार्यं यज्ञदत्तेन कार्यम् इति। सा अपेक्षा अध्याहृतेन केनचित् निवर्तनीया। अस्य इदं कार्यं, देवदत्तस्य इदं कार्यं, यज्ञदत्तस्य इदं कार्यम्, अस्य इदं कार्यम् इति अत्यन्त सरलतया वदति। अस्य इदं कार्यम् इति वक्तव्यं। यस्य इदं कार्यं स एव नियोज्यः इत्युच्यते। यस्य इदं कार्यं भवति सः नियोज्यः इति उच्यते। नियोज्यो नाम ज्ञातम्। इदानीं नियोज्य शब्दार्थः ज्ञातः। नियोज्य सहि यः कार्यं स्वकीयत्वेन बुध्यते इति प्रकरणपञ्चिका। नियोज्य सः यः कार्यं स्वकीयत्वेन बुध्यते, मम इदं कर्तव्यम् इति यः जानाति सस्य नाम नियोज्य। तत्र स्वर्गकामः नियोज्यः, विश्वजिता यजेत इति। अत्रापि अध्ययनस्थलेपि अर्थज्ञानकामः नियोज्यः भवितुमर्हति इति सिद्धान्ती वदति। यद्यपि कथञ्चित् परप्रयुक्त अनुष्ठानादेव आत्मलाभः सम्भव स्यात्, तथापि न तावता कार्यत्वं सिद्ध्यति। तत्र सम्यक् परिष्करोति। परप्रयुक्त अनुष्ठानादेव आत्मलाभः सम्भवति। आत्मा नाम अध्ययनम्। अध्ययनं तावत् कश्चन अध्यापनं करोति चेदेव अध्ययनं भविष्यति। अध्यापनं विहितं, प्राभाकरः वदति अध्यापनं विहितम्। अध्यापनं तावत् कस्यचित् अध्ययनं विना न भवति। तेनैव अध्ययनस्य आत्मलाभः भवति। आत्मनः आत्मा नास्ति, आत्मनः स्वलाभः। स्वलाभः अध्ययनं लभ्यते। अध्यापन परप्रयुक्त अध्यापन प्रयुक्त अनुष्ठानादेव आत्मलाभः स्यात्। परप्रयुक्त अध्ययनेन परः अध्यापनं, परः नाम स्वं नाम गुरुः। अध्यापनम् अध्यापनं कर्तव्यम् इति विहितम्। अध्यापनं कर्तव्यं चेत् अध्ययनं तु लभ्यते एव। चेत् न तावता कार्यत्वं सिद्ध्यति। अत्र परः नाम अध्यापनं, न तावता कार्यत्वं सिद्ध्यति। एतत् पारिभाषिकं पदं। न तावता कार्यत्वं सिद्ध्यति। कार्यत्वम् अध्ययनस्य न भवति। कुतः कुतः न हि कृतिसाध्यता मात्रं कार्यत्वं वदति। अध्यापनविधिप्रयुक्तम् अध्ययनम् इति भवता उच्यते। तदानीम् अध्ययनं कार्यं न भवति। कार्यं तु अध्यापनमेव भवति। अध्यापनं वस्तुतः कार्यं तु अपूर्वमेव भवति। अध्ययनस्य कार्यत्वं न भवति इति वदति। कुतः अध्ययनस्य कार्यत्वं न भवति? कृतिसाध्यत्वम् अध्ययनस्य अस्ति किल। न हि कृतिसाध्यता मात्रं कार्यत्वं, कृतिसाध्यत्वमात्रं कार्यत्वं नास्ति। किं तर्हि यत् कृतिसाध्यं कृतिं प्रति प्रधानभूतं तत् कार्यमित्युच्यते। कृत्युद्देश्य प्रधानं नाम उद्देश्यं। कृतिसाध्यं प्रधानं तत् कार्यम् अभिधीयते। प्रधानं नाम उद्देश्यं। कृतिसाध्यं कृति उद्देश्यं च भवति। प्राधान्यं च कृतेः तदुद्देशेन प्रवृत्तिः। किं नाम प्राधान्यम् इति पृच्छते चेत् तत्र वदति तदुद्देशेन प्रवृत्तिः इति। तदुद्देशेन प्रवृत्तिः एव प्राधान्यं भवति। प्राधान्यं च कृतेः तदुद्देशेन प्रवृत्तिः इति। तत्र यदुद्देशेन तत्र प्राधान्यं तु कृति विषयस्य वक्तव्यं खलु। वदामि सम्यक् अत्र विवृणोमि। कृति प्राधान्यं नाम कृतिं प्रति
उद्देश्यत्वं पश्यतु कृतिं प्रति उद्देश्यं किं भवति इति चेत् तेषां मते कृतिं प्रति उद्देश्यम् अपूर्वमेव तद् कृतिसाध्यं भवति कृतिं प्रति उद्देश्यमपि भवति कथम् इति अहं वदामि पङ्क्तिसमन्वयकाले वदामि ततश्च अध्ययननियोगेन कार्येण भवता अवश्यं पुरुषव्यापार उद्देश्येन भवितव्यम् अत्र अध्ययननियोगः अध्ययन अपूर्वम् इति मन्यताम् नियोगः इति शब्दः मया पूर्वमेव उक्तः नियोगः अपूर्वं कार्यम् इति पर्यायशब्दः परन्तु केनचित् आकारेण पर्यायत्वं केनचित् आकारेण एते भिन्नाः शब्दाः तर्हि एकैव शब्दः भवतु तथा नास्ति आकारभेदः वर्तते आकारभेदः नाम अप्येकदन्त हेरम्ब लंबोदर गजाननाः अप्येकदन्त हेरम्ब लंबोदर गजाननाः इत्यस्ति अमरकोशे एते सर्वेपि शब्दाः गजाननवाचकः परन्तु प्रवृत्तिनिमित्तभेदः वर्तते किल एकदन्तत्वम् अन्यत् लंबोदरत्वम् अन्यत् तद्वत् कार्यत्वम् अन्यत् नियोगत्वम् अन्यत् अपूर्वत्वम् अन्यत् एवञ्च शक्यतावच्छेदकभेदस्तु अस्ति परन्तु एतानि पदानि सर्वाण्यपि अपूर्वमेव वदन्ति तद् मनसि धर्तव्यं पुनः भवान् न पृच्छतु किञ्चित् आलोच्यैव गन्तव्यम् अत्र किं भवति अध्ययननियोगः वर्तते अध्ययननियोगः कार्यम् इति वक्तव्यम् इति मन्यताम् अध्ययननियोगः कार्यम् इति वक्तव्यं चेत् अध्ययननियोगः पुरुषव्यापार उद्देश्यः भवेत् कृत्युद्देश्यत्वम् इत्युक्तं किल कृत्युद्देश्यत्वम् अस्ति चेदेव अध्ययननियोगः कार्यम् इति वक्तुं शक्यते पङ्क्तिं पश्यन्तु प्राचीनपङ्क्तिः अध्ययननियोगेन कार्येण भवता शत्रन्तप्रयोगः कार्यं भवति चेत् अवश्यं पुरुषव्यापार उद्देश्येन भवितव्यम् पुरुषव्यापार उद्देश्यत्वं तत्र वक्तव्यम् पुरुषव्यापारः नाम अत्र कृतिरेव विवक्षिता एवं पुरुषव्यापार उद्देश्यत्वं तत्र वक्तव्यम् कृतिरेव पुरुषव्यापार उद्देश्यत्वं वक्तव्यं न च असति नियोज्ये तदुद्देशेन कश्चित् प्रवर्तेत भवता किमुक्तम् अध्ययनस्य नियोज्यः नास्ति इति किल भवता आक्षिप्तं नियोज्यः नास्ति इति भवता आक्षिप्तं नियोज्यः नास्ति चेत् अध्ययननियोगस्य कार्यत्वं कथं भवति न च असति नियोज्ये तदुद्देशेन अध्ययननियोगोद्देशेन कश्चित् प्रवर्तेत अध्ययननियोगः नाम अध्ययनाभिन्नं अध्ययन साध्यम् अपूर्वम् इत्येव तेषां इदं पारिभाषिकं पदं नियोगः एव सर्वत्र प्रधानभूतः नियोगः एव शास्त्रार्थः नियोगः एव वाक्यार्थः अत्र पश्यन्तु कथं तत्र तान् दूषयति अध्यापनविधिना हि प्रवर्त्यमानो माणवकः कथञ्चित् अध्ययनमात्रम् अनुतिष्ठेत् न तु अपूर्वम् उद्दिशेत् अध्यापनविधिना माणवकः अध्ययनं करोति इति भवान् वदति आचार्य पूर्वस्मिन् पङ्क्तौ असति नियोज्ये तदुद्देशेन तत्शब्देन नियोगः ग्राह्यः वा उत उद्देश्यो ग्राह्यः नियोग असति नियोज्ये तदुद्देशेन अध्ययननियोगोद्देशेन कश्चित् न प्रवर्तते कथमिति उपपादनं करोति अध्यापनविधिना हि प्रवर्त्यमानो माणवकः अध्यापनविधिना हि प्रवर्त्यमानः माणवकः अयं माणवकः अध्यापनविधिना प्रवर्त्यमानः तथा किल भवता उच्यते प्राभाकरेण तथा उच्यते अध्यापनविधिना प्रवर्त्यमानो माणवकः कथञ्चित् अध्ययनमात्रम् अनुतिष्ठेत् न तु अपूर्वम् उद्दिशेत् अध्यापनविधिः अस्ति अयम् अध्यापनं करोति गुरुः अध्ययनं विना अध्यापनं तु न भवति तदानीं माणवकः कथञ्चित् प्रवर्त्यमानः इत्युक्तं गुरुः माणवकम् आनयति अरे वद इषेत्वा इति वदति सः कथञ्चित् अनन्यगतिकतया इषेत्वा ऊर्जेत्वा इति वदति एवम् अर्थः अथवा
अध्यापनविधिना माणवकः अध्ययनं करोति इति स्वसिद्धान्ते नास्ति। अतः कथञ्चित् इत्युक्तं। भवदुक्तरीत्या माणवकः अध्ययनं करोति इत्येव भवतु। भवति चेदपि सः किं कुर्यात्? अध्ययनम् अनुतिष्ठेत्। अध्ययननियोगं सः न उद्दिश्येत्। तस्य उद्देश्यभावः नास्ति। इदम् उद्देश्यम् इति भावना तस्य नास्त्येव। अध्ययननियोगः मया कार्य सम्पादनीयः किमपि नास्ति। यथा सः अध्ययनं नेच्छति, सः अध्ययनं नेच्छति। सः यदि स्वर्गार्थम् अध्ययनं करोति इति मन्यता, तर्हि सः मम तु स्वर्गः अपेक्षितः, तदर्थम् अपूर्वम् अपेक्षितम् इति कृत्वा अपूर्वम् उद्दिश्य अध्ययनं कुर्यात्। सः तु आकृष्य बलात् तत्र आनीतः वर्तते। तत्र उपनयने तु उच्यते किल, ब्रह्मचार्यसि बाढम् अनन्तरम् आचार्याधीनो भव बाढं मा सुषुप्ताः इति उच्यते। आचार्याधीनो भव इत्यस्ति किल। एवं तत्र एवं मा सुषुप्तः नाम अहनि स्वापः न कर्तव्यः इति वर्तते। तदपेक्षया द्वितीयवाक्यं पश्यतु, आचार्याधीनो भव। आचार्याधीनत्वम् उक्तमस्ति, अतः सः अरण्यगतिगतया करोति। अस्तु, प्रकृतं पश्यामः। न हि तस्य तद् उद्देश्यं प्रमाणाभावात् अपूर्वम् उद्दिश्य सः अध्ययनं कुर्यात् वा? तत्र किमपि प्रमाणं नास्ति। तत्र प्रश्नः, इष्टिः भवति, प्रसिद्धा इष्टिः, दर्शपूर्णमास इष्टिः, तत्र प्रयाजादिकम् अङ्गं। तत्र प्रयाजाद्यपूर्वम् उद्दिश्य अनुष्ठानं करोति वा न वा? करोति। यः इष्टिं करोति तेन अङ्गानुष्ठानं कर्तव्यम्। अङ्गानुष्ठानकाले प्रयाजादिकम् उद्दिश्य अङ्गानुष्ठानं सः करोति किल। तत्र करोति किल। तत्र भवतः प्रयाजाद्यपूर्वम् उद्दिश्य अयम् अङ्गानुष्ठाता करोति इति भवता उच्यते किल। तद्वत् अत्रापि भवतु। अत्रापि किं भवति? अध्यापनविधिप्रयुक्तम् अध्ययनं, तथापि अध्ययननियोगम् उद्दिश्य माणवकः अध्ययनव्यापारं करोति। स्वीक्रियतां चेत् तत् इदं विपरीतं निदर्शनं। प्रयाजादि अपूर्वाणि दर्शपूर्णमास अपूर्व उपकारीणि। दर्शपूर्णमास अपूर्वम् अस्माकम् अपेक्षितं चेत् प्रयाजाद्यपूर्वम् अपेक्षितम् उपकारीणि। प्रधानापूर्वं प्रति अवान्तरम् अपूर्वं तद् अधिकृतेन पुरुषेण तत्सिद्ध्यर्थम् उद्दिश्य क्रियमाणानि। दर्शपूर्णमासयोः अधिकृतः कश्चन पुरुषः, अथवा एवमर्थः, तदधिकृतेन पुरुषेण दर्शपूर्णमास अपूर्वे अधिकृतेन पुरुषेण तत्सिद्ध्यर्थं दर्शपूर्णमास अपूर्वसिद्ध्यर्थं प्रयाजादि अपूर्वाणि क्रियमाणानि। पश्यन्तु, तेषां प्रयोगः अपूर्वाणि क्रियमाणानि इति। अपूर्वाणि क्रियमाणानि वर्तन्ते। अतः यद् असत्यपि साक्षात् नियोज्योपादाने, प्रयाजादीनां विषये नियोज्य उपादानं नास्ति। समिधो यजति तनूनपातं यजति इत्यादि वाक्यानि तत्र वर्तन्ते। तत्र तु इदं समिधो यजति स्वर्गकामः इत्यादि कामपद समभिव्याहारः तत्र नास्ति। कामपद समभिव्याहारः तत्र नास्ति। अतः यत् असत्यपि साक्षात् नियोज्योपादाने, साक्षात् नियोज्य उपादाने, साक्षात् नियोज्य नोपात्तः तथापि कार्यत्वं लभन्ते। प्रयाजादि अपूर्वाणि कार्यत्वं लभन्ते। कथं? दर्शपूर्णमास अपूर्व उपकारित्वं वर्तते, उपकारित्वं वर्तते। तर्हि तथैव भवतु। अध्ययननियोगः अध्यापननियोगं प्रति उपकारी अस्ति। अतः तत्र नियोज्य उपादाने असति अपि तदर्थम् अनुष्ठानं भवतु इति चेत् तथा नास्ति। अध्ययननियोगस्य तु न अन्य औपैकत्वं। अत्र पश्यतु, अध्ययनं किमर्थमिति भवान् वदति, प्रभाकरः अर्थज्ञानार्थमिति वदति। अध्ययनम् अध्यापनविधिप्रयुक्तं तदस्तु। अध्ययनस्य फलम् इत्यत्र उभयोः विवादः नास्ति। अर्थज्ञानार्थम् अध्ययननियोगस्य तु न अध्यापननियोग औपैकत्वं
न अन्य औपयिकत्वं यतः तद्रूपेण उद्देश्यता स्यात् यतः तद्रूपेण तद्रूपेण नाम अध्यापन नियोग उपयोगित्वेन अध्ययन नियोगः अनुष्ठेयः इति वक्तुं न शक्यते कुतः अध्यापन नियोगः वर्तते किल अध्यापन नियोगार्थत्वम् अध्ययन नियोगस्य नास्ति अर्थज्ञानस्य च नियमफलत्वेन नियोग अपेक्षत्वात् तत्र अर्थज्ञानं नियमस्य फलं अर्थज्ञानं नियमस्य फलं तत् नियमस्य फलम् अर्थज्ञानं तत्र किमस्ति नियोग अनपेक्षत्वादि तस्य अपेक्षत्वादि नियोग अनपेक्षत्वादिति पाठः कर्तव्यः अर्थज्ञानं तावत् नियमस्य फलं नियम अनपेक्षत्वात् इति नियोग अनपेक्षत्वात् अर्थज्ञानं तावत् नियमस्य फलं नियमफलत्वेन नाम नियमफलकं वेदाध्ययनं भवति वेदाध्ययनेन किं भवति अर्थज्ञानं भवति इदम् अर्थज्ञानं वेदाध्ययनेन भवति इत्युच्यते किल वेदाध्ययनेन अर्थज्ञानम् इति कुतः उच्यते इति चेत् वेदाध्ययनेन अर्थज्ञानं भवति इत्यनेन नियमः सिद्ध्यति नियमफलकत्वं भवति तत्र अध्ययनफलम् अर्थज्ञानम् अध्ययनफलम् अर्थज्ञानं पंक्तिं मया पंक्त्यर्थः अन्यथा उक्तः पुनः मया उच्यते अर्थज्ञानस्य च नियमफलत्वेन नियोग अनपेक्षत्वात् तत्र अर्थज्ञानं तावत् अध्ययनस्य फलं नियोगः अत्र नापेक्ष्यते नियमफलं भवति नियोगः नियमः विधीयते चेत् नियमो विधीयते इति मन्यते तत्र नियोगः फलं स्यात् यत् दृष्टं फलं भवति तत्र नियोगः न भवति अर्थज्ञानम् अध्ययनस्य फलं नियोगस्तु नियमस्य फलं नियमफलत्वेन यः नियोगः वर्तते तं नियोगम् अर्थज्ञानं नापेक्षते अध्ययनं क्रियते अर्थज्ञानं भवति भवता किं पृष्टम् शास्त्रं नियोगाय बुध्यते खलु शास्त्रेण नियोगः बुध्यते अर्थज्ञानं तु अनुज्ञापनामात्रम् इति आगतम् अनुज्ञार्थत्वं नियोगार्थता एव शास्त्रेण बोध्यते अर्थज्ञानार्थतायां तु अनुज्ञामात्रम् इति प्रभाकरेणेव उक्तं तद् मतस्य अनुवादः सिद्धान्तो नास्ति तत्र एकस्य मतस्य खण्डनकाले सम्भवन्तः पक्षाः उच्यन्ते वैरूप्यम् इति पृष्टम् अनुज्ञार्थत्वं तत्र एकस्यैव नियोगार्थत्वम् अर्थज्ञानार्थत्वम् इति उभयार्थत्वं भवति इति प्रश्ने सति सः एवं शङ्कितवान् एकम् अनुज्ञायते एकं फलम् अनुज्ञायते एकं फलं शास्त्रेण बोध्यते इति मध्ये शङ्कितं तेषां सिद्धान्तः कः तदुपरि विचारः कर्तव्यः प्राचीनग्रन्थेषु एवं रीतिः भवति का रीतिः भवति तैः उच्यमानमेव एतैः खण्ड्यते इति नास्ति एवं वक्तुं शक्यते वा एवं वक्तुं शक्यते वा इति संभावितपक्षाणां तत्र दूषणं कर्तव्यं किल तर्कताण्डवं भवता न पठितं वा तर्कताण्डवे तत्र 16 विकल्पः 10 विकल्पः सर्वं भवति दशापि पक्षाः तैः स्वीकृताः इति नार्थः तत्र एकः पक्षः अवश्यं तैः स्वीकृतः भवत्येव इति मया एवं गृहीतः अध्ययन नियोगः अध्यापन नियोगं प्रति उपयोगी इति यदि वक्तुं शक्यते यदि अध्ययन नियोगस्य अन्यार्थत्वं सिद्धं स्यात् अन्यार्थत्वं तु नैव सिद्धम् अध्ययन नियोगस्य अर्थज्ञानार्थत्वम् अस्ति खलु अस्याः पङ्क्तेः तावद्दूरम् अर्थः वक्तुं न शक्यते अस्याः पङ्क्तेः एव अर्थः भवति तत्तु भवदुक्तः विषयः पूर्वमेव उक्तः किल अत्र अस्ति अध्ययन नियोगस्य तु न अन्योपयिकत्वं तदेव सः विषयः गतः तदुपरि वदति अर्थज्ञानस्य च नियमफलत्वेन
नियोग अनपेक्षत्वात् इति वदति। तस्य अर्थः पश्यन्तु, अर्थज्ञानं नियमस्य फलम्, अतः नियोगं नापेक्षते इति यथाश्रुतार्थवर्णनं यदि क्रियते तर्हि नियमस्य अर्थज्ञानं कथं प्रयोजनं भवितुमर्हति? अध्ययनस्य अर्थज्ञानं फलम् इति प्रश्नः भविष्यति। अतः अस्माभिः एवम् उक्तमस्ति, अर्थज्ञानस्य व्याख्यानेपि तथैव वर्तते। अर्थज्ञानस्य नियमफलत्वेन वर्तमानः यः नियोगः, तं नियोगम् अर्थज्ञानं नापेक्षते। अतः नियोगः तत्र न भवत्येव। नियमफलत्वं कथं सिद्धम्? अर्थज्ञानस्य अध्ययनमात्रेणैव यदि लभ्यते अर्थज्ञानं लभ्यते। किमर्थम् इदम् अर्थज्ञानं किमर्थम् अत्र प्रयोजनरूपेण उच्यते इति प्रश्नाय सति नियमः उच्यते किल, नियमफलकत्वम् अध्ययनेनैव अर्थज्ञानं सम्पादनीयम् इति यो नियमः, सः नियमः अर्थज्ञानस्य फलम्। नियम एव अर्थज्ञानस्य फलम्। अनन्तरं वदामि, पाठानन्तरं पृच्छतु वदामि। तस्मात् अस्य कार्यत्वसिद्धये अवश्यं नियोज्य कल्पनीयः। अस्य नाम अध्ययनस्य कार्यत्वसिद्धये अवश्यं नियोज्य कल्पनीयः, नियोज्यः अवश्यं कल्पनीयः इति। यच्च अध्यापनविधेः उपनयनद्वारम् अध्ययन प्रयोजकत्वम् उक्तं तदपि अयुक्तं। यदि भवान् नियोज्यं कल्पयति तर्हि अध्ययन विधि प्रयुक्तम् अध्ययनं भविष्यति। स्वाध्यायोऽध्येतव्यः इत्यत्र नियोज्यः यदि कल्प्यते तर्हि अध्ययनं स्वविधि प्रयुक्तं भविष्यति, अध्ययन विधि प्रयुक्तं भविष्यति इति। यच्च अध्यापन विधेः उपनयनद्वारम् अध्ययन प्रयोजकत्वम् उक्तं तदपि अयुक्तं। तत्र वदति अध्यापन विधिः वर्तते, अध्यापन विधेः उपनयनद्वारम् अध्ययन प्रयोजकत्वं पश्यन्तु। अध्यापन विधिः, अयम् अध्यापन विधिः उपनयनद्वारा अध्ययनं प्रयोजयति इति भवतां पक्षः। उपनयनम् अङ्गम् अध्यापनस्य, तत्र उपनयनं तावत् उपनय आसक्तिद्वारा भवति। तत्र उपनय आसन्नः भवति सः, तस्य शेषत्वं कथं भवति? न किञ्चित् कुर्वतः शेषत्वम् इति रीत्या तेन किञ्चित् क्रियते चेदेव उपनयनस्य तद्वारा शेषत्वं, तद्वारा शेषत्वम् अङ्गत्वं भवति। तर्हि तेन अध्ययनं कर्तव्यम् इति भवता उक्तं, तदपि अयुक्तम्। उपनयन प्रयुक्तेरेव अभावात्, अध्यापन प्रयुक्तम् उपनयनम् इत्येव अयुक्तं प्रथमतः। तद्वारेण अध्यापन प्रयुक्तिः दूरापहस्ता। तत्र उपनयनम् अध्यापन प्रयुक्तम्, उपनयनद्वारा अध्यापनेन अध्ययनं प्रयुक्तं भवति। पंक्तिः एवमेव अत्र वक्तव्या। उपनयन प्रयुक्तेरेव अभावात्, उपनयन प्रयुक्तेरेव अभावात् इत्यस्ति किल, तत्र किं भवति? उपनयन प्रयुक्तेरेव अभावात्, उपनयनं प्रयुक्तम् अध्यापन प्रयुक्तम् इत्येव न स्वीक्रियते। उपनयनस्य अध्यापन प्रयुक्तत्वमेव नास्ति। उपनयनस्य अध्यापन प्रयुक्तत्वम् अस्ति चेत् उपनयनम् अध्यापन प्रयुक्तम् अस्ति। अतः अध्ययनं तत्र अन्तर्गतं भवति इति वक्तव्यं, तद् वक्तुं न शक्यते। तत्र तद्वारेण अध्यापन प्रयुक्तिः दूरापास्ता। उपनयनम् अध्यापन प्रयुक्तम्, इदम् उपनयनम् अध्यापनाङ्गं, तर्हि अध्ययनं मध्ये अन्तर्भवति इति उक्तं किल, तदेव नास्ति इति वदति। कथं? त्वाप्रत्ययेन हि समानकर्तृकत्वमेव उच्यते, तेन एकप्रयोगता कल्प्यते। तत्र त्वाप्रत्ययः वर्तते, उपनीयतु यशिष्यम् इति त्वाप्रत्ययः वर्तते। त्वाप्रत्ययेन किं लभ्यते? समानकर्तृकत्वं लभ्यते। समानकर्तृकयोः पूर्वकाले त्वा, तत्र त्वाप्रत्ययेन अंगाङ्गिभावः कथं लभ्यते? अंगाङ्गिभावस्तु एकप्रयोगतावशात् कल्पनीयः।
केवलं त्वाप्रत्ययमात्रेण अङ्गाङ्गिभावः न भवति। तत्र उदाहरणं तत्र मीमांसाशास्त्रे त्वाप्रत्ययमात्रेण अङ्गत्वं नास्ति इति अन्यत्रापि उक्तमस्ति। तद् अनन्तरं वदामि। त्वाप्रत्ययमात्रेण अङ्गाङ्गिभावः न भवति। प्रयोगोऽपि एकः अपेक्षितः। प्रयोगः एकः अपेक्षितः। द्वितीयया तु साक्षात् अङ्गित्वमेव उच्यते। उपनीयतु यः शिष्यम् इति द्वितीयया साक्षात् अङ्गित्वं लभ्यते। उपनयनस्य अंगी भवति शिष्यः इति लभ्यते। यथा त्रिवृतायूपपरिव्याणं यूपार्थं न उपाकरणार्थं पश्यन्तु। त्रिवृतायूपं परिवीय आग्नेयं सवनीयं पशुम् उपाकरोति इति वाक्यं। तत्र यूपः वर्तते किल, त्रिवृता रज्जुः भवति किल, रज्जुवा तत्र परिव्याणं कर्तव्यं। परिवीय त्रिवृत् रज्जुः इति। त्रिवृत् रज्जुः नाम रज्जुवाः एवं किं भवति त्रैगुण्येन एवं तद्वत् त्रिवृता यूपं परिवीय इत्यस्ति। तत्र त्वाप्रत्ययः वर्तते। त्वाप्रत्ययः अस्ति चेदपि उपाकरणं प्रति परिव्याणं न अङ्गं, यूपाङ्गमेव, यूपसंस्कारार्थं भवति तत् परिव्याणम्। एवम् उपनयनमपि माणवकसंस्कारार्थं न अध्यापनार्थम्। उपनयनं माणवकसंस्कारः न तु अध्यापनस्य अङ्गं। स्मृतिगतश्च त्वाप्रत्ययः प्रत्यक्षवेदगतावत्तु वसन्ते ब्राह्मणमिति द्वितीया अतोपि माणवकार्थत्वम् इति। तत्र उपनीयतु यः शिष्यम् इत्यत्र त्वाप्रत्ययः स्मृतिगतः। उपनीयतु यः शिष्यं वेदमध्यापयेत्। तत्र त्वाप्रत्ययः स्मृतिगतः। तेन स्मृतिगतेन त्वाप्रत्ययेन भवता किम् उच्यते? तत्र अध्यापनं प्रति उपनयनम् अङ्गम् इत्युच्यते। वो लेप् त्वास्थाने वर्तते इति कृत्वा एतेपि त्वाप्रत्ययः इति वदन्ति, अहमपि त्वाप्रत्ययः इति वदामि। तत्र स्मृत्य अध्यापनाङ्गत्वं लभ्यते इति मन्यतां भवतां दृष्ट्या मन्यतां। तथापि वसन्ते ब्राह्मणम् उपनयीत इत्यस्ति। प्रत्यक्षवेदगता द्वितीया। 8 वर्षं ब्राह्मणम् उपनयीत। इदं वाक्यं तु स्मृतिगतमेव वर्तते। अन्यद् वाक्यम् अस्ति इति भाति। ब्राह्मणम् उपनयीत इति तत्र श्रुतिगतं वाक्यं। वसन्ते ब्राह्मणम् इति अस्ति इति भाति। 8 वर्षं ब्राह्मणम् उपनयीत इति तु स्मृतौ वर्तते। 8 वर्षपदघटितं वाक्यं वर्तते। वसन्ते ब्राह्मणम् इति द्वितीया। अतोपि माणवकार्थत्वं। तत्र तु अध्यापनं नोक्तं किल, तत्र अध्यापनं नोक्तम् इति। ब्राह्मणोपनयीत इत्येव अस्ति। भवतु माणवकसंस्कारः तद्वारेण तु अध्यापनाङ्गं न अध्ययनाङ्गम् इति चेत् माणवकसंस्कारः भवतु। उपनयनं माणवकसंस्कारः तद्वारा अध्यापनाङ्गं भवतु इति पुनः पृच्छति सः। अन्तरङ्गत्वात् अध्ययनस्य तादर्थ्यमेव संस्कारस्य युक्तम्। अध्ययनं तावत् अन्तरङ्गं समानाधिकरणं। यत्र संस्कार उपनयन संस्कारो भवति तत्रैव अध्ययनं भवति। उपनयन संस्कारः माणवके भवति, अध्यापयिता अन्यः इति। अन्तरङ्गत्वात् अध्ययनस्य तादर्थ्यमेव संस्कारस्य युक्तं। तादर्थ्यं ज्ञायते किल, तदर्थत्वम्। अध्ययनमपि फलवद् अध्यापनमपि तयोः कस्यायं माणवकसंस्कारः अङ्गं भवतु इत्यपेक्षायाम् अध्यापनस्य पुरुषान्तरगामित्वेन बहिरङ्गत्वात् माणवकगत अध्ययनार्थत्वमेव युक्तम्। इदं स्पष्टमस्ति। माणवकसंस्कारः अयम् अध्यापनाङ्गं वा अध्ययनाङ्गं वा बहिरङ्गं भवति अध्यापनं। तदर्थम् इदं नास्ति। यथैव हि भिन्ननिष्ठत्वात् यथैव हि अध्ययनस्य आचार्यकसिद्धिप्रयोजनताम् अनादृत्य वेदमधीत्य स्नायादिति स्मृतिं बाधित्वा अन्तरङ्गत्वाद् अर्थज्ञानार्थतैव आश्रीयते। तथा उपनयनस्यापि अध्ययनार्थता वेदितव्या। तत्र वदति प्राभाकरं प्रति पृच्छति, भोः अध्ययनं
आचार्यक सिद्धि प्रयोजनकम् अध्ययनेन किं भवति आचार्यकं तस्य सिद्ध्यति इति प्रश्नः तत्र वदति तस्य आचार्यकं सिद्ध्यतु इत्येतदर्थम् अयम् अधीते वा स्वस्य अर्थज्ञानार्थम् अधीते स्वस्य अर्थज्ञानार्थम् अधीते न तथा नास्ति तथापि अयम् आचार्याधीनः किल अतः तत्र आचार्यकसिद्ध्यर्थम् अधीते अयं नेच्छति चेदपि आचार्यकसिद्धिः प्रयोजनम् इति प्राभाकरः पुनः उक्तम् प्राभाकरः न पूर्वपक्षी उक्तवान् तदानीं प्राभाकरः उक्तवान् तथा नास्ति तत्र अध्ययनस्य अर्थज्ञानमेव प्रयोजनम् अन्तरङ्गत्वात् अर्थज्ञानमेव प्रयोजनं तेन किं भवति वेदमधीत्य स्नायादिति स्मृतेर्बाधः भवति यतः अध्ययन अनन्तरं स्नानं कर्तव्यम् इति सा स्मृतिः वदति अर्थज्ञानार्थत्वम् अध्ययनस्य भवति चेत् अर्थनिश्चयपर्यन्तम् अनेन स्थातव्यमेव वर्तते तर्हि विचारः कर्तव्यः एव अत्र कश्चन विचारः भवति अनन्तरम् अहं वदामि वार्तिके कृतः वेदमधीत्य स्नायादि इत्यत्र स्मृतेर्बाधः भवता उच्यते किल स्मृतेः कथं बाधः भवान् यदि अध्ययनम् अर्थज्ञानार्थम् इति वदति तर्हि अर्थज्ञानपर्यन्तम् अध्ययनं भवति तदनन्तरं स्नानं कर्तव्यं का अनुपत्तिः इति कश्चन प्रश्नः भवति प्रश्नः ज्ञायते किल प्रश्नः भवति समाधानं तु अग्रे वक्ष्यति अयं विचारः न्यायरत्नमालायां कृतः अत्र तु वेदम् अधीत्य स्नायात् इत्यत्र इति स्मृतिं बाधित्वा अन्तरङ्गत्वात् अर्थज्ञानार्थतैव भवता आश्रिता वर्तते तथा उपनयनस्यापि अध्ययनार्थता वेदितव्या उपनयनस्यापि अर्थज्ञानार्थत्वं वक्तव्यम् अवगतं वा भवतैव अर्थज्ञानार्थत्वं स्वीकृत्य स्मृतिबाधः उक्तः किल स्मृतिबाधं स्वीकृत्य अर्थज्ञानार्थता उक्ता अर्थज्ञानार्थता स्वीकारेणैव स्मृतेर्बाधः उभयथापि वक्तुं शक्यते परन्तु अत्रापि उच्यते अध्ययनम् अर्थज्ञानाङ्गम् उपनयनस्यापि अध्ययनाङ्गत्वं भवति अध्ययनस्य यथा वा अर्थज्ञानार्थत्वम् अन्तरङ्गत्वात् तथैव उपनयनमपि अन्तरङ्गत्वात् अध्ययनार्थमेव भवति स्मरणादपि पाणिनीयात् अध्ययनाङ्गतैव उपनयनस्य अवगम्यते पाणिनिः अपि स्मरति अध्ययनाङ्गता हि स्मरन् आचार्यकरणे नयतेः आत्मनेपदं विधत्ते तत्र भगवान् पाणिनिः उपनयनम् अध्ययनाङ्गम् इति स्मरति तथा स्मरन्नेव सः आचार्यकरणे नयतेः आत्मनेपदं विधत्ते अध्ययनार्थत्वम् उपनयनस्य भवति अवगम्यते वा उपनयनस्य अध्ययनार्थत्वं भवति उपनयनस्य अध्ययनार्थत्वं भवति इति आचार्यस्य पाणिनेः अभिप्रायः आचार्यकरणे नयतिः आत्मनेपदी भवति आचार्यकरणे नाम वदामि तत्र सूत्रमस्ति सम्माननोत्सञ्जन आचार्यकरण ज्ञानभृति विगणन वेषुयः इति तत्र णी प्रापणे इति धातुः सः धातुः एतेषु अर्थेषु प्रयुज्यते चेत् आत्मने पदे एव भवति आत्मनेपदी भवति णीञ् धातुः यद्यपि उभयपदी धातुः नयति भवति नयते परस्मैपदी भवति वा नयति नयते नैव भवति न भवति किल नयति इत्येव सत्यं समीचीनं नयति इति धातुः नयति इत्येव भवति नयते इति न भवति नास्ति उभयपदित्वं नास्ति तस्य धातोः अस्तु तत्र नयति इति भवति तत्र णीञ् धातुः यदि इत् ग्राह्यमिति भवति अत्र नीङ् प्रापणे नीङ् ङित् नास्ति खलु इत् भवति यत्र
किञ्चित् पश्यन्तु नीञ् धातुः नयते इति भवति स्वरितं ञितः कर्तृभिप्राय क्रियाफले ञित् चेत् उभयपदी भवति तदेव मयापि उच्यते नयते भवति वा नयते भवति किल ञित् खलु इति सत्यं अहं वदामि अनन्तरं विचारं कुर्वन्तु स्वरितञितः कर्तृभिप्राये क्रियाफले इति सूत्रं वर्तते तत्र नयति नयते इति उभयमपि भवति अयम् आचार्यः अध्यापनार्थम् एव यदि उपनयनं करोति इदम् उपनयनं यदि आचार्यफलगामि आचार्यफलार्थं यदि भवति तर्हि तु स्वतः एव तत्र आत्मनेपदं भविष्यति तर्हि सम्माननोत्सञ्जन आचार्यकरण ज्ञानभृति विगणन येषु नियः इति सूत्रारम्भः व्यर्थः वृत्तिकारः उक्तवान् अकर्तृभिप्रायः सूत्र अकर्तृभिप्रायार्थः सूत्रारम्भः इति वृत्तिकारः उक्तवान् व्याकरणवृत्तिकारः तेन काशिकावृत्तिकारः इति मन्ये तत्र तेन किं ज्ञायते अकर्तृभिप्रायार्थः इति कथनेनैव एते तटस्थाः ते प्राभाकराः अपि न भाट्टाः अपि न तटस्थाः तैः इदम् उक्तम् अध्ययनाङ्गतां हि स्मरन् आचार्यकरणे नयतेः आत्मनेपदं विधत्ते अध्यापनाङ्गत्वे हि कर्तृभिप्रायत्वात् क्रियाफलस्य क्रियाफलं कर्तरि अभिप्रेतम् इति कृत्वा ञित्वादेव आत्मनेपदं सिद्ध्येत् अत्र त्रित्वादेव इति पाठः वर्तते ञित्वादेव आत्मनेपदं सिद्ध्येत् उपनीयतु यशिष्यम् इति क्त्वाप्रत्ययो हि कथञ्चित् दर्शपूर्णमासाभ्याम् इष्ट्वा इतिवत् असत्यपि अंगांगी भावे अवकल्पते पुनर्विधानञ्च आत्मनेपदस्य अत्यन्त अनर्थकम् तस्माद् अध्ययनाङ्गम् उपनयनं स्यात् उपनीयतु यशिष्यम् इत्यत्र क्त्वाप्रत्ययः अस्ति तेन क्त्वाप्रत्ययेन उपनयनम् अध्यापनाङ्गं लभ्यते इति तत्र मया किम् उक्तं मीमांसाशास्त्रे कुत्रचित् क्त्वाप्रत्ययः अस्ति चेदपि एकप्रयोगः नास्ति इति कृत्वा अंगाङ्गिभावः न स्वीक्रियते दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत इति वाक्यमस्ति दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत दर्शपूर्णमास इष्टिः प्रथमतः कर्तव्या अनन्तरं सोमयागः कर्तव्यः इति साधारणक्रमः परन्तु दुर्ब्राह्मणत्वं सम्भवति तत्र परम्परया सोमरसं यः न पिबति तस्य दौर्ब्राह्मण्यम् इति महान् दोषः भवति तदर्थं सोमयागः कर्तव्यः कश्चन एवं तिष्ठति मया बहुकालात् इदं न कृतम् अहं दुर्ब्राह्मणः भवेयम् इति बहु वेगः भवति सः किं करोति झटिति सोमयागं कर्तुम् इच्छति आधानं कर्तव्यम् इष्टिः कर्तव्या अनन्तरं सोमयागः कर्तव्यः तस्य तु सोमपूर्वक आधानम् इत्युच्यते सोमपूर्वक आधानं नाम आधानं करोति सोमयागं करिष्यति अनन्तरमेव इष्टिः तस्य यस्सोमेन यक्ष्यमाणः वा तन्नर्तुं पृच्छेन्न नक्षत्रम् इति एकं वाक्यमस्ति सोमेन यष्टुं यः सिद्धः वर्तते ऋतु नक्षत्रादिकं किमपि न पृच्छेत् सः सामान्यतः वसन्तकाले एव आधानं कर्तव्यं ब्राह्मणेन तस्य तु किं भवति शिशिर ऋतौ आशा आगता इदानीं सोमयागः कर्तव्यः तर्हि नर्तुं पृच्छेन्न नक्षत्रम् यः सोमेन यक्ष्यमाणः इति वाक्यमिति मन्ये अस्तु प्रकृते पश्यामः तत्र दर्शपूर्णमासाभ्याम् इष्ट्वा इत्यत्र त्वाप्रत्ययः अस्ति परन्तु दर्शपूर्णमासयागस्य सोमयागस्य च अंगाङ्गिभावः नास्ति पुनर्विधानञ्च आत्मनेपदस्य अत्यन्तानर्थकम् आत्मनेपदस्य पुनर्विधानं सम्मानन उत्सञ्जन इति सूत्रे पुनर्विधानम् अत्यन्तम् अनर्थकं भवेत् तस्मात् अध्ययनाङ्गम् उपनयनं स्यात् किञ्चित् ज्ञापयति अत्र किं किञ्चित् अध्ययनाङ्गत्वं ज्ञापयति अध्ययनाङ्गत्वं स्पष्टमस्ति किल अकर्तृभिप्रायार्थः पुनरारम्भः इत्युक्तौ तत्र इदम् उपनयनं तत्र
अध्यापनाङ्गं नास्ति इति लभ्यते किल आचार्यस्य कृते उपनयनं नास्ति माणवकस्य कृते आचार्याभिप्रायकत्वे स्वत एव आत्मनेपदत्वं लब्धम् इति फलस्य अन्यकार्यत्वे न च न स्यात् तज्जन्यसंस्कारो हि माणवकसमवायी तज्जन्यसंस्कारः माणवकसमवायी सत्यं तत्र पृच्छति न स्यात् प्राचीनभाषा किम् अस्माभिः उक्तं दुष्टं नास्ति तत्र स्वतः एव आत्मनेपदं भवितुम् अर्हति इति भवता उक्तं स्वतः आत्मनेपदं न भवति उपनयनं क्रियते उपनयनेन फलं यद् भवति माणवके भवति संस्कारः भवति आचार्ये न भवति अतः परस्मैपदमेव भविष्यति तदर्थम् आत्मनेपदं विहितम् इति चेत् तज्जन्यः संस्कारो हि माणवकसमवायी इति सत्यं माणवकसमवेतोऽपि न तदर्थः भवन्मते माणवकसमवेतः सत्यं सर्वेषां मते माणवकसमवेतः संस्कारः परन्तु अयं संस्कारः तदर्थः नास्ति इति किल भवता उच्यते कर्तृत्वं च फलस्य कर्तृभिप्रायत्वं न तु तत्समवायः सूत्रकारः भगवान् पाणिनिः कर्तृभिप्राये क्रियाफले इत्युक्तवान् कर्तृनिष्ठे क्रियाफले इति नोक्तवान् कर्तरि अभिप्रेतत्वं कर्तृवृत्तित्वेन इच्छा विषयत्वं कर्तृर्थत्वं च फलस्य कर्तृ अभिप्रायत्वं कर्तरि अभिप्रायः यस्य सः कर्तृभिप्रायः कर्तृविशेषक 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 फलाश्रयत्व प्रकारक इच्छा अथवा कर्तृवृत्तित्व प्रकारक फल विशेषक इच्छा विषयत्वं फले कर्तृभिप्राये क्रियाफले इत्यत्र अन्वयः फलं कर्तरि भवतु इति इच्छा अन्यथा हि अग्नीन् आदधीत इति आत्मनेपदं न स्यात् अग्नीन् आदधीत वसन्ते ब्राह्मण अग्नीन् आदधीत इति आत्मनेपदं तत्र अग्न्याधानं क्रियते किल अग्न्याधानस्य फलं किम् अग्निसिद्धि अग्नयः अग्नयः सिद्ध्यन्ति त्रेताग्निः सिद्ध्यति अग्नीन् आदधीत इति आत्मनेपदं न स्यात् आधान फलस्य आहवनीयत्वादेः अग्निसमवेतत्वेन कर्मसमवायाभावात् कर्तृसमवायाभावात् ततः पूर्वं साधारणः अग्निः इदानीम् आहवनीयः गार्हपत्यः दक्षिणाग्निः इति व्यवह्रियते ततः पूर्वं तु नास्ति किल अग्नावेव संस्कारः तर्हि तु किं कर्तव्यम् अग्नीन् आदधाति इत्येव भवितव्यम् आदधीते इति कथमस्ति इति चेत् तत्र आधानफलस्य आहवनीयत्वादेः अग्निसमवेतत्वेन कर्तृसमवायाभावात् तेन किं लभ्यते तत्र फलम् अस्ति चेदपि तन्नेष्टम् अनेन स्वस्य अहिताग्नित्वम् इष्टम् इयञ्च स्मृतिः उपनीय तु यशिष्यम् इति अतः बलीयसी द्वितीया श्रुतिः उक्तमेव पुनः वदति उपनीय तु यशिष्यम् इति तु स्मृतिः द्वितीया श्रुतिः ब्राह्मणम् उपनीयत इति श्रुतिः बलीयसी तस्मात् न अध्यापनाङ्गम् उपनयनम् इति न तद्वारेण अध्ययनस्य प्रयुक्तिः न अध्यापनाङ्गम् उपनयनम् इति न तद्वारेण उपनयनद्वारा अध्यापनस्य प्रयुक्ति अध्यापननिष्ठ प्रयोजकत्वम् अध्यापनस्य प्रयुक्तिः नाम अध्यापननिष्ठा प्रयुक्तिः इति अर्थः नास्ति अध्यापन निरूपिता प्रयुक्तिः अध्यापनस्य अध्ययनस्य नास्ति यच्च उपनीतस्य व्यापारापेक्षायाम् इत्यस्ति अत्र शीर्षकाणि सन्ति किल तत्र दृष्टिः मास्तु शीर्षकाणि तत्र